श्रीमात्रे नमः। अभिरामि स्तोत्रम्। नमस्ते ललिते देवी श्रीमत्सिंहासनेश्वरी भक्तानामिष्टदे मातः अभिरामि नमोऽस्तुते। चन्द्रोदयं कृतवती ताटङ्केन महेश्वरी आयुर्देहि जगन्मातः अभिरामि नमोऽस्तुते। सुधाघटेश श्रीकान्ते शरणागतवत्सले आरोग्यं देहि मे नित्यम् अभिरामि नमोऽस्तुते। कल्याणि मङ्गलं देहि जगन्मङ्गलकारिणि ऐश्वर्यं देहि मे नित्यम् अभिरामि नमोऽस्तुते। चन्द्रमण्डलमध्यस्थे महात्रिपुरसुन्दरी श्रीचक्रराजनिलये अभिरामि नमोऽस्तुते। राजीवलोचने पूर्णे पूर्णचन्द्रविधायिनि सौभाग्यं देहि मे नित्यम् अभिरामि नमोऽस्तुते। गणेशस्कन्दजननी वेदरूपे धनेश्वरी विद्यां च देहि मे कीर्तिम् अभिरामि नमोऽस्तुते। सुवासिनी प्रिये मातः सौमाङ्गल्यविवर्धिनि माङ्गल्यं देहि मे नित्यम् अभिरामि नमोऽस्तुते। मार्कण्डेय महाभक्तसुब्रह्मण्यसुपूजिते श्रीराजराजेश्वरी त्वं ह्यभिरामि नमोऽस्तुते। सान्निध्यं कुरु कल्याणी मम पूजागृहे शुभे बिम्बे दीपे तथा पुष्पे हरिद्रा कुङ्कुमे मम अभिराम्या इदं स्तोत्रं यः पठेच्छक्तिसन्निधौ आयुर्बलं यशो वर्चो मङ्गलं च भवेत् सुखम् इति श्री अभिरामि भट्टार कृत श्री अभिरामि स्तोत्रम्। నా ఈ ప్రయత్నం మీకు నచ్చినట్లయితే భక్తి అన్లిమిటెడ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకుని మీ అభిప్రాయాలను కామెంట్స్ రూపంలో తెలియజేయండి.